श्वानि देव सवितर्तुरितानि परासुव यद्भद्रं तन्न आसुव वाक्यकारं बलूचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिरहरदिवन्तोष्टुल्यमानोऽप्यगुणो विभर्गजयतेतराम् पूर्वार्धे ततावस्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भगवद्भ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे 18 पाठाः गतपाठाः प्रवृत्ताः। अत्र आ, अस्मिन् 18 पाठे तत्र स्याद्विदः संस्रवदीर्ण वसावहृलिह श्लेषश्वसश्च इति सूत्रस्य अवशिष्टानि अवसायः अवहारः लेहः श्लेषः श्वासः इति इमानि उदाहरणानि पठितानि। ततः दुन्योरनुपसर्गे इति सूत्रं पठितम्। दु अपि च नि इत्यनयोः द्वयोः धातोः अनुपसर्गे सति णप्रत्ययः भवति इति अस्य अर्थः दृष्टः। दुनोतीति दावः इति उदाहरणं दृष्टम्। ततः उक्तं यत् नीसाहचर्यात् सानुबन्धकात् दुनोतेरेव णः। यः तु नाम स्वादिगणस्थात् धातोः एव तत्र णप्रत्ययः भवति। भ्वादिगणस्थः यः धातुः तस्मात् तु पचाद्यच् एव भवति। अतः दावः दवः इति उदाहरणद्वयं तत्र साध्यते युक्त्या। ततः नी धातोः नयति इति नायः नायः इति उदाहरणं साधितम्। उपसर्गे सति तु एष णप्रत्ययो न भवति। अतः प्रदवः प्रणयः इत्येव भवति, न तु प्रदावः प्रणायः इत्यपि इति सविस्तरं विचारितम्। ततः विभाषाग्रहः इति सूत्रम् अस्माभिः पठितम्। तत्र ग्रह उपादाने इति अस्मात् धातोः णप्रत्ययः विभाषा भवति, नाम विकल्पेन भवति। पक्षे अच् प्रत्ययः अपि भवति। किञ्च देवत्रातो गलौग्राह इत्यादि कारिकया महाभाष्यकारेण शाच्छोरन्यतरस्यामिति सूत्रे व्यवस्थितविभाषा स्थलानि यानि परिगणितानि तेषु स्थलेषु इदमपि स्थलम् अन्यतमं भवति विभाषाग्रहः इति। अतः विशिष्टया व्यवस्थया भवतीत्यंशे नित्यतया प्रवर्तते जलचरार्थे। जलचरार्थे नित्यतया णप्रत्ययः भवति, तेन ग्राहः इत्येव रूपं भवति। किञ्च नक्षत्र विशेषार्थे अथ
पृथ्वी बुध शुक्रादिग्रहार्थे तत्र अणप्रत्ययस्य अभावः अपि नित्यत एव भवति, अच् प्रत्ययः एव भवति, ग्रहः इति च रूपं भवति इति एतावान् विषयः अस्माभिः गते पाठे पठितः। मन्ये एष विषयः भवतां स्पष्टः स्यात्। अधुना तावत् वयम् अग्रिमं विचारम् अत्र पठिष्यामः। एषः 18 पाठः आसीत्। अधुना अस्मत्क्रमे 19 पाठः पूर्वकृदन्तप्रकरणस्य अस्य आरब्धो भवति मान्यः। अग्रे उच्यते तत्र भवतेश्च इति काशिका इति कथयति, पश्यन्तु। इति काशिका नाम काशिका इत्याख्ये ग्रन्थे तत्र भू इति धातोः अपि णप्रत्ययः विकल्पेन भवति, पक्षे अच् प्रत्ययः भवति इति काशिकाकारः कथयति इति भट्टोजिदीक्षितः वदति। ततः तस्य उदाहरणमपि दीयते। भवो देवः संसारश्च, यत् भूधातोः अच् प्रत्ययः यस्मिन् पक्षे भवति, नाम अणप्रत्ययः यस्मिन् पक्षे न भवति, भवतेश्चेति वार्तिकेन, तदा भूधातोः अच् प्रत्यये सति सार्वधातुकार्धातुकीर्तनेन धातोः गुणे सति भो अ एचो यवायावः इत्यनेन अवादेशे सति भव अ भव विभक्तिकार्ये कृते भवः इति रूपं सिद्धं भवति। तस्य अर्थः उच्यते। देवः संसारश्च, नाम भव देवः, देवः अथवा महादेवः, तस्य नाम एकं नाम भवः इति भवति। अथवा संसारस्य कृते अपि भवशब्दस्य प्रयोगः भवति। भवबन्धनात् मोचयति हरिभक्तिः इति वदन्ति खलु। भवस्य बन्धनं भवबन्धनं, भवः नाम संसारः, इदं जगत्, एष प्रपञ्चः इति। देवः इत्यपि अर्थः अस्ति। इति तु अच् प्रत्ययपक्षे। ततः णप्रत्ययपक्षे तु भावः इति रूपं सिद्धं भवति। तत्र किमपि नास्ति, अणित् अस्ति, अतः अचोङ् इत्यनेन सूत्रेण वृद्धिः जायते। भू इत्यत्र विद्यमानस्य ऊकारस्य औ इति वृद्धिः जायते। भौ अ आवादेशे सति भाव अभाव विभक्तिकार्ये च कृते भावः इति रूपं सिद्धं भवति। समीचीनम्। इति तु काशिकाकारस्य मतम्। नमस्कारः महोदय। आं महोदय, नमो नमः। नमस्कारः। तत्र भवतेश्च इति काशिका इति उक्तम्। महोदय, अथ ते वाल्यूम् वर्धयति वा? अस्तु, अधुना श्रूयते? आं, श्रूयते श्रूयते। अस्तु, भवतेश्च इति काशिका इति वार्तिकेन तत्र न प्रत्यय भवति वा? किं भवति? तदेव न प्र यत् सूत्रेण कृतं तदेव। तदेव किल, परन्तु अच् प्रत्यय केन सूत्रेण भवति तर्हि? नन्दिग्रहि पचादिभ्यो योनिभ्यः च। यथा अम्, गतसूत्रे ग्राहः ग्रहः इत्यत्र विचारः कृतः, हा सत्यं। स एव विचारः अत्रापि समानरूपेण अस्ति। नन्दिग्रह पचादिगणे अस्ति इति कृत्वा। आमाम् आमाम्। अस्तु, आकृतिगणः अस्तु महोदय। तथा आम्।
इति काशिकाकारं मते अस्ति। इदानीं काशिकायाम् इदम् उक्तं, भाष्ये तु नास्ति, सूत्रकारेण नोक्तं, भवतेश्च इति वचनं। वार्तिककारेण न उक्तं, भवतेश्च इति वचनं, परन्तु एतद् वचनं काशिकाकारेण उक्तम् अस्ति वार्तिकरूपेण। तर्हि मुनित्रयस्य दृष्टौ कथम् एष प्रयोगः सिद्धः भवति? कः? भवः भावः। प्रयोगद्वयं तु प्रसिद्धम् अस्ति, सिद्ध्यति। अतः तत्र भाष्यमतम् अपि उपस्थापयति। भट्टोजीदीक्षितमहोदयः कथयति, भाष्यमते तु प्राप्त्यर्थात् चुरादि ण्यन्तात् अच्। अर्थात् एतस्यां सामान्यतया वदामि, तत्र चुरादिगणे एकः धातुः पठितः अस्ति भूप्राप्तौ। भूसत्तायाम् इति तु भुवादिगणस्य प्रथमः धातुः, परन्तु चुरादिगणे एकः धातुः भूप्राप्तौ इति पठितः दृश्यते। हम्म। तत्र तस्मात् धातोः सः प्राप्त्यर्थकः नाम प्रापयति, भावयति इति रूपं भवति। कोऽर्थः? प्रापयति इति अर्थः जायते। हम्म। तर्हि कथयति, ण्यन्तात् अच् नाम किं प्रापयति इति चेत् स्वकार्यं प्रापयति। व्याख्याता अपि तत्र कथयति, संसारः अस्मान् स्वकार्यं खलु प्रापयति। वयं यः कोऽपि संसारम् आगतः यः, सः कार्यं विना स्थातुं न शक्नोति। किमपि न करोति चेत्, शयनमेव करोति चेत् शयनमपि एकं कार्यमस्ति खलु। केषाञ्चन एवं खलु। उत्तमम् अनुत्तमं, रुच्या अरुच्या कथञ्चित् वा कार्यं करणीयमेव भवति यदा अस्मिन् एतं संसारं प्रति आगच्छति कोऽपि। अतः उच्यते प्रापयति स्वकार्यम् इत्यादिकं तत्र पश्यतु व्याख्याता कथयति। भावयति प्रापयति स्वकार्यम् इति अर्थे भूप्राप्तौ इति चुरादि ण्यन्तात्। चुरादिगणेशः धातु पठितः अस्ति, अतः भू इति धातोः स्वार्थे णिच् प्रत्ययः भवति। केन? सत्या सत्यापपाश रूप वीणा श्लोक तूल श्लोक तूल लोम त्वच वर्म वर्ण चूर्ण चूर्ण चुरादिभ्यो णिच् अनेन सूत्रेण सः स्वार्थे भवति, नाम धातोः अर्थे एव भवति, तस्य इ अवशिष्यते। तर्हि पश्यन्तु, चुरादिणन्त्यात् भू इ भवि इति णिजन्तः धातुः सम्पन्नः भवति। तर्हि अचुन्यणिति इत्यनेन भू इत्यत्र विद्यमानस्य ऊकारस्य वृद्धिः जायते, भौ इ। ततः आवादेशे सति भावि इति जायते। तत उच्यते भावि इत्यस्माद् अच् प्रत्यये णिलोपे, नाम अच् प्रत्ययः भवति केन? नन्दिग्रहिपचादिभ्यो ल्युणिन्यचः। णन्ताः अपि तत्र अन्तर्भावयितुं शक्यन्ते तस्य गणस्य आकृतिगणत्वात्। णिलोपे णेः लोपः भवति। भावशब्दः इत्यर्थः, नाम भावशब्दः सिद्धः भवति भाष्यकारमतेन। भवशब्दः तु स्वयमेव सिद्धः। यत्र भ्वादिगणस्य धातुं स्वीकुर्मः तत्र भवः इति रूपमपि सिद्धं भवति, नन्दिग्रहिपचादिभिरुणिने चैत्यनेनैव अच् प्रत्ययं कृत्वापि। अतः भाष्ये एवमेतत् प्रयोगद्वयं साधितं वर्तते। अतः पृथक्तया भवतेश्चेति वक्तव्यस्य अपेक्षा नास्ति। यद्यपि इदं सत्यं यत् एषा विभाषाग्रहः, एषा व्यवस्थितविभाषा अस्ति। यथा एतया विभाषया ग्राहः ग्रहः इत्यत्र व्यवस्था कृता, तद्वत् एषा एषा एव व्यवस्थितविभाषा
भूधातोः अपि व्यवस्थां कर्तुं शक्नोति, यतः व्यवस्थितविभाषा अस्ति सा खलु। ग्राहविषये अपि व्यवस्थां करिष्यति प्रयोगानुरोधेन, भूधातोः अच् प्रत्ययस्य णप्रत्ययस्य प्रत्ययस्यापि व्यवस्थां करिष्यति। अतः काशिकाकारस्य भवतेश्च इति वचनं यदि समर्थनीयं, तर्हि विभाषाग्रहः इत्यनया व्यवस्थितविभाषया एव अत्र भवतेश्च इति स- वार्तिकस्य माध्यमेन अथवा वार्तिकस्य कल्पनया भवः भावः इति रूपद्वयं सिद्धं भवति, क्लेशः नास्ति। परन्तु यदि भाष्यकारेण कुत्रचित् प्राप्त्यर्थात् हेतुमण्यन्तात् अच् उक्तः अस्ति, तर्हि अस्माभिः भाष्यकारस्य मतमेव अत्र प्राधान्येन स्वीकरणीयम्, आदरणीयम्। समीचीनम्। अतः प्रकृते अ, भाष्यकारेण तथा उक्तं, तर्हि काशिकाकारस्य मते तथा आदरः न करणीयः इति दीक्षितस्य अभिप्रायः। नाम एकप्रकारेण इदं खण्डनमेव भवति काशिकाकारस्य। नाम तत्र भाष्यम् उल्लङ्घ्य किमर्थं लिखितवान्, का वा अपेक्षा अस्ति। यदा भाष्ये अन्ये उपायाः सन्ति तर्हि ते उपायाः आश्रयितुं शक्यन्ते खलु। भाष्ये कुत्र अस्ति इति तु न जानामि, न द्रष्टव्यं भविष्यति। अत्र विभाषाग्रहे तस्य भाष्यं न दृश्यते अष्टाध्यायी.com मध्ये। अतः एकवारम् इदं सूत्रं व्याख्यातम् अपि स्यात् वा न वा इत्यपि द्रष्टव्यम्। अस्तु, यदि भाष्यकारेण इदं सूत्रं न व्याख्यातं तर्हि अन्यत्र वा एषः विचारः उक्तः स्यात्, भाष्यं दृष्ट्वा एव एतद् वयं वक्तुं शक्नुयाम। एकक्षणं तर्हि कदाचित् स्पष्टतां कुर्मः एव, यतः विषयः आरब्धः एव अस्ति खलु। 31143, 3 1 143, एक सेकंड। 3 1 143, ये हमारा संस्कृत पुस्तकालय है और यहाँ महाभाष्य है। तीसरा अध्याय शायद यहाँ होगा। 3 1 143 किं चलति, एक क्षण। 3 1 3 1, हाँ, ये तो पांचवा सूत्र है, आगे चलते हैं। अत्र कुत्रचित् स्यात् वा, पश्यन्तु। 3 1 1, 3 1 13, बस इतना सा है, अग्रे गच्छा। 3 1 3, एक क्षण, 33, इतोपि अग्रे। 3 1 86, इतोपि अग्रे। 1 दीर्घम, हाँ, 95, इतोपि अग्रे। हाँ, द्वितीयपादे पृष्ठः किञ्चित् पृष्ठे गन्तव्यम्। 3 1 143, हाँ, ये तो तत्रैव। 49 45, नैव भाष्ये विभाषाग्रहः इति तु नास्ति। पश्यन्तु, अत्र पश्यन्ति, ज्वलितिकसन्तेभ्यो णः 3 1 140, तनोते रूपसङ्ख्यानो एतत् सर्वम् अस्माभिः पठितम्, अवतानः इत्यादि। तदनन्तरं 3 1 45 अस्ति, सम्यक्। अस्तु, विभाषाग्रह इति सूत्रं भाष्ये न व्याख्यातं चेदपि अन्यत्र कुत्रचित् भूल भावशब्दविचारः कृतः स्यात्। सः विचारः कुत्र कृतः स्यात् तत्तु पश्यामः यदा महाभाष्यं द्रक्ष्यामः। अधुना तर्हि दीक्षितस्य वचनमेव अस्माकं सविधे प्रमाणं भवति, यत् भाष्यकारेण प्राप्त्यर्थ परन्तु व्याख्यात्र अपि लेखनीयं खलु। भावयति प्रापयति स्मरणस्फुरति भावशब्दः इत्यर्थः। नाम भाष्यकारेण कस्मिन् सूत्रे इदम् उक्तमिति व्याख्यात्रापि वक्तव्यं खलु, न उक्तवान्। अस्तु,
कदाचित् तत्त्वबोधिनिकारः वदेत् काशिकेति भाष्ये त्वेतद्वार्तिकं नास्ति इति तन्मते भावशब्दः भावशब्दः असाधुरित्यत आह भाष्यमते त्विति। ह? भावशब्दः अत्र किञ्चित् मिस्प्रिण्ट् जातमस्ति एकवारम् अष्टाध्यायी.com मध्ये पश्यामः एतत् किम् तत्त्वबोधिनी पश्यामि। अत्र पश्य भावशब्दः असाधुरित्यत आह तथा कथम् भाष्यमते त्विदं वार्तिकं नास्ति तन्मते भावशब्दः असाधुः तथा कथम् यदि तत्त्वबोधिनिकारः एवं कथयति यत् भाव तन्मते तन्मते नाम किं मते भाष्यकारस्य मते तर्हि भाष्यकारस्य मते भावशब्दः असाधुः इत्यतत अत्र लेखने अपि दोषः अस्ति इत्यतत परन्तु अस्तु पाठः तु एवमेव दृश्यमानः अस्ति असाधु इत्यतः तथा चेत् तर्हि मूले तु दीक्षितस्य अन्यः एव ध्वनिः अस्ति खलु पश्यन्तु किमुक्तवान् प्रश्नः तत्र काशिकामतस्य खण्डनमस्ति इत्येव अस्ति न महोदय। भाष्यमते तु तत् सत्यं परन्तु भाष्यमते अपि भावशब्दः सिद्ध्यति इति दीक्षितः कथयन् अस्ति खलु पश्यन्तु भावाः अस्तु। पदार्थाः नाम भावाः पदार्थाः भवन्ति हम्म। भाष्यमते तु प्राप्त्यर्थात् हि प्राप्त्यर्थात् चुरादिणन्तात् अच् नाम भाष्यकारे भावः प्राप्नुमः सत्यं। प्राप्त्यर्थे भावशब्दः साधितः अस्ति परन्तु अस्तु। तत्त्वबोधिनिकारः अत्र किं कथयन् अस्ति पश्यन्तु तन्मते भावशब्दः असाधुः इत्यत आह भाष्यमते त्विति एकक्षणं भाष्ये तेषु नास्ति नाम भाष्यकार तन्मते तर्हि अत्र भाव हा। तच्छब्देन भाष्यकारः एव ग्राह्यः खलु ओ एवं वा। अस्तु नास्ति इति तन्मते भावशब्दः असाधु इत्यतः आह भाष्यमते तु किमस्ति तत्र तु इति वा। मूले अस्ति खलु भाष्यमते तु इति नाम एवं पङ्क्तिः उक्ता इति भावः ओ एवं। भाष्यमते तु प्राप्त्यर्थात् चुरादिणन्तात् अचि इति उच्यते हा तर्हि तर्हि एकत्र तु भाष्यकारस्य एवं मतम् उपस्थापयति भावः इति भाष्यकारेण साधितं वर्तते सत्यं। मूलकारः मूलकारः परन्तु तत्त्वबोधिनिकारस्तु किमपि अन्यदेव वदति किं भाष्यमते तु एतद् वार्तिकं नास्ति इति तन्मते भावशब्दः असाधुः नाम तन्मते नाम किं मते भाष्यकारस्य एव मतं खलु यतत्र भाष्यकारस्य प्रसङ्गमारब्धवान् अस्ति एषः बाल काशिका हा हा। काशिकाकारमध्ये तु असाधु इति वक्तुं न शक्यते अतः सः तु साधनाय भवतेश्चेति वार्तिकम् उक्तवान् अस्ति अतः तन्मते यदि एषः असाधुः तर्हि भाष्यकारः तर्हि वचनविरोधः जायमानः अस्ति खलु एषः यदि बालमनोरमायां किम् अस्ति तर्हि महोदय किमपि न भाष्ये। तथा तेन तु समर्थनमेव कृतमस्ति अत्र पश्यन्तु अस्तु। ननु भवतेश्चरणविकल्पस्य भाष्यादर्शनात् कथं भाष्यमते भावशब्दः इत्यतः भाष्ये भाष्यमत् इति भावयति प्रापयति स्वकार्यमित्यर्थः भूप्राप्तो इति चुरादिणन्तात् भाव इत्यस्मात् अच्प्रत्ययेन लोपे भावशब्दः इत्यर्थः इति हा तत्तु सम्यक् अस्ति यत् उक्तं भाष्य तदेव अस्ति किल। परन्तु एषः यद् वदति न भाष्ये कुत्र अस्ति इति तु द्रष्टव्यं अस्तु। द्वाभ्यामपि भाष्ये कुत्र अस्ति इति नोक्तं द्वाभ्यां नाम काभ्याम् एतेन बालमनोरमाकारेण तत्त्वबोधिनीकारेण च ताभ्यां कुत्- भाष्ये कुत्र इति नोक्तम् अस्तु तर्हि भाष्यं मतं भवितुमर्हति कदाचित् भाष्ये क्वचित् भावप्रयोगः प्रकारान्तरेण भाव इति शब्दः प्रकारान्तरेण साधितः स्यात् कुत्र इति निर्देशः करणीयः खलु तन्न एताभ्यां कृतम् अतः एकवारम् अहम् अत्र अधुनैव शेखरग्रन्थं द्रष्टुम् इच्छामि क्षणमेकम् शेखरपुस्तकम् अस्ति अष्टाध्यायी मध्ये अपि अस्ति परिभाषेन्दु शेखरः इत्युक्ते परिभाषेन्दु शेखरः एव भवति वा। नैव नैव लघुशब्देन शेखरः ओ लघुशब्देन। एकक्षणं लघुशब्देन शेखरः तत्र कार्यं प्रचलति इतोपि सर्वेषां सूत्राणां नास्ति
ओ अष्टाध्यायी अपि च ओके। शेखरव्याख्या सर्वेषां सूत्राणां नास्ति अपि इत्यपि अस्ति। नाम अस्तु अपि एवम्। सर्वाणि सूत्राणि न व्याख्यातानि सन्ति। अस्तु अस्तु। शीलिका एतज्जातं पठिष्यते अत्र विभाषाग्रहः भवति। किमपि वदति वा एषः पश्यामः। न, किमपि न उक्तं। स्याद्वधा स्यादिति छेदौ व्याख्यानात् तेन जलचरे इति इदं शाच्छोद्यत्र भाष्ये स्पष्टम्। अह, किमपि नोक्तवान् अस्तु, चिन्ता नास्ति। अतः तत्त्वबोधिनिकारस्य एषा पङ्क्तिः अधुना भ्रमं जनयति। भ्रमं जनयति चेत् तर्हि अत्र एतत् चिन्तनकोटु एव एतादृशविचाराः स्थापनीयाः। तत्त्वबोधिनिकारेण एतत् सम्यक् नोक्तम् इति अहं न वदामि। अस्माकमेव अवगमने काचित् न्यूनता स्यात्, परन्तु शङ्कावसरः तु अस्ति एव यत् एतद् वार्तिकं भाष्ये नास्ति। तन्मते भावशब्दः असाधुः। तन्मते नाम अत्र भाष्यकारः एव तच्छब्देन ग्राह्यः खलु। तन्मते यदि एष शब्दः असाधुः, तर्हि कथं मूले भट्टोजिदीक्षितेन एतस्य प्रयोगस्य सिद्धिः भाष्यकारस्य उद्धरणं पुरस्कृत्य क्रियमाणा अस्ति, किञ्च काशिकाकारस्य भवतेश्च इति वचनं अ, वस्तुतः नापेक्षितं। भाष्यकारस्य मतेन एव एतत् प्रयोगद्वयमपि सिद्ध्यति, भवः भावः इति। तर्हि भाष्यकारस्य मतेन भवः भावः इति यदि सिद्ध्यति, तर्हि भावशब्दः असाधुः कथं भोः? कथं तत्त्वोदनिकारः एवं कथयति? एषः अस्ति अत्र विषयः। अस्तु, चिन्ता नास्ति। अस्माभिः मूलं तु अवगतं खलु। मूलस्य कः आम्। विचारः? अहं- विषयः तु स्पष्टः। व्याख्या भ्रामयन्ती अस्ति चेत् तस्याः भ्रमणं तस्यामेव त्यजामः सद्यः। भवती भ्रमन्ती भवतु, वयं तु मूलस्य अवगमनं कृत्वा अग्रे गच्छामः। महोदय तत्त्वबोधनीकारः कः अस्ति? श्रीमान् ज्ञानेन्द्र सरस्वती महोदय। ज्ञानेन्द्रसरस्वती। भट्टोजि बालमनोरमायाः। श्रीमान् वासुदेव दीक्षित महोदय। अस्तु अस्तु महोदय, धन्यवादः। एतौ प्रायः उभौ अपि दाक्षिणात्यौ आस्तां वा। एकक्षणम् एकक्षणम्। वासुदेव दीक्षित महोदयस्तु दाक्षिणात्य एव आसीत् इति मम दृढतया स्मरणम् अस्ति। एकक्षणं। ज्ञानेन्द्रसरस्वती वा तत्त्वबोधनीकारः? ज्ञानेन्द्र सरस्वती महोदय, पश्यन्तु। ज्ञानेन्द्र सरस्वती अयं श्रीमद्भट्टोजि न न दृश्यते महोदय। अहं न किमपि दर्शयामि। अस्तु, तथापि दर्शयामि। अस्तु अस्तु, अत्र दर्शयामि। एकक्षणम्। अत्र हा, प्रथमे भागे दर्शयामि। अत्र उपोदघाते अस्ति, पश्यन्तु। अधुना दर्शयामि। कुत्र रवि खुल्ला। हा, अत्र पश्यन्तु। अस्य हाँ हाँ सत्यं सत्यं। उपोदघाते अत्र अस्ति। हम्म। वासुदेवदीक्षित प्रणीतया बालमनोरमा ज्ञानेन्द्र अत्र सरस्वती पश्यन्तु। विरचिता तत्त्वबोधिनी। हाँ सम्यक्। श्री ज्ञानेन्द्र सरस्वती महोदय अयं भट्टोजि दीक्षितस्य शिष्यः आसीत् इति प्रसरति विद्वत्सु किं वदन्ति। विद्वत्सु एवं विचारः अस्ति। प्रायशः प्रौढमनोरमाक्षराणामेव व्याख्यायाम् उद्धरणात् सम्भाव्यते च इयं। नाम प्रौढमनोरमाग्रन्थं पुरस्कृत्य प्रचलति एषा व्याख्या। यदि सत्यमिदं तर्हि भट्टोजिदीक्षितसमकालोऽयम् इति अनुक्तमपि सिद्धमेव। नाम सः भट्टोजिदीक्षितसमकालिकः एव आसीत् ज्ञानेन्द्रसरस्वती। अस्तु अस्तु। सन्न्यासाश्रमपुरुषोऽयमिति नाम्नैव सुप्रसिद्धं। नाम सरस्वती सन्यासिनां नाम्नः पुरतः भवति। एवं वा? अस्तु अस्तु। श्रीवामनेन्द्रस्वामी इति नाम अपि अनेन ग्रन्थसमाप्तौ लिखितम्। अन्यः कोऽपि अस्य देशकालादिवृत्तान्तो न ज्ञायते अस्माभिः। नाम एषः कुत्रत्यः आसीत् इति न ज्ञायते। अतः परन्तु तदेव एषः 99% प्रौढमनोरमायाः कापि पेस्ट् कृतवान् अस्ति, परन्तु बहुत्र बहु किमपि उपयोगी अपि लिखितवान् अस्ति। का प्रौढव्याख्या
प्रौढमनोरमा तु काशिकायाः व्याख्यानम् नैव अस्ति नैव किल? सिद्धान्तकौमुद्याः व्याख्या भवति। ओ अस्तु अस्तु, क्षम्यताम्। भट्टोजिदीक्षितेन स्वयं लिखिता च भवति। हा, तत्र प्रौढमनोरमा, तत्र अस्याः काशिकायाः तु तत्र पदमञ्जरी, अपि च किमस्ति तत्र? न्यासः न्यासः, सत्यं सत्यं, क्षम्यताम्। पदमञ्जरीकारः हरदत्तः, न्यासकारः अपि कश्चन सरस्वती एव अस्ति वा इति स्मरामि। अस्तु। सत्यं हा, सत्यम्, ओके। तर्हि अस्य स्थानं कुत्र इति तु न ज्ञायते। अग्रे वासुदेव दीक्षितविषये पश्यन्तु। बालमनोरमायाः अन्ते या समाप्तिसूचिका पुष्पिका, पुष्पिका नाम तत्र शब्दानामेव एका पुष्पाकृतिः निर्मीयते, तत्र शब्दाः लिख्यन्ते। तस्याम् अस्य महाविदुषः परिचयः उल्लिखितः। ततः इदं विज्ञायते यत् श्रीमहादेववाजपेयी राजिसुतः श्री वाजपेयीतो लब्धविद्योऽयं श्रीवासुदेवदीक्षितः नन्दरायविद्वत्सार्वभौमस्य अध्वर्युः अनुगृहीतश्चासीत्। आनन्दरायश्चायं भोसलचोलदेशाधिपतिनां तञ्जोरराजानां शिशाहजी श्री शरभजी तुकोजी नामधेयानां त्रयाणां मन्त्रि कार्यं अस्तु। येषां राज्ञां समयः 1684 ख्रीस्ताब्दारभ्य 1736 ख्रीस्ताब्दपर्यन्तं निर्धारित तद्देशवासिभिः इत्यादि इत्यादि समयः भवितुमर्हति। बालमुरमे प्रथमप्रकाशकः श्रीचन्द्र ख्रीस्ताब्द दाक्षिणात्योऽयमिति च पूर्वोक्तया पुष्पिकया प्रसिद्ध्येव। दक्षिणे अपि तमिळ्नाडु कर्णाटक बार्डर् मध्ये कुत्रचित् भवति एषा तञ्जावूर् इति किमपि अस्ति तत्र, अहं स्मरामि, कर्णाटक तमिळ्नाडु आम् बार्डर् आम् महोदय। कुत्रचित् तञ्जावूरु ऊरु ऊरु अर्थात् ग्रामः, तञ्जावूर्, हा हा। ग्रामः इति भवति कन्नडभाषायां। तमिळ्नाडु मध्ये तमिळ्नाडु मध्ये अस्ति वा? हा, तर्हि तमिळ्नाडुदेशीयः एषः। तञ्जावूर्। बृहदीश्वर हा, मन्दिरम् अस्ति, हा, तत् प्रमुखः तत् मन्दिरमस्ति बृहत्। मन्दिरम्। एवं वा? हा, तर्हि प्रसिद्धं स्थलम् अत्र ज्ञातं। हा, तर्हि तत्रत्यः एषः महोदयः आसीत्। अपि च जैमिनीयमीमांसासूत्राणाम् अद्धर्वमीमांसा कुतूहलाख्यावृत्तिः एतन्निर्मितं नाम मीमांसाशास्त्रे यस्य पाण्डित्यमासीत्। अस्तु। एवं कर्मकाण्डे मीमांसाशास्त्रे इत्यादिषु बहुत्र श्रमं कृतवान्। अस्तु, प्रकृतमागच्छामः। आम् आम्, क्षम्यतां महोदय। चिन्ता नास्ति, तद् एतादृशप्रसङ्गव्याजेनैव कदाचित् इमाः चर्चाः भवन्ति। हा, तर्हि अस्तु, ततोऽधिकारेण तथा उच्यते। किमर्थमुच्यते एतद् इतोपि अनुसन्धानविषयः भवितुमर्हति। मूलस्य तु अस्माकं स्पष्टता अत्र जाता एव स्यात् इति अहं भावयामि। तर्हि वदन्तु, कोऽपि प्रश्नः अथवा अग्रिमं सूत्रं गच्छामि। प्रश्नः नास्ति महोदय, अस्तु, अस्तु। सकाशम्। अग्रे सूत्रमस्ति गेः कः इति। तद्वाक्यमपि भवितुमर्हति। भोः, गेः कः अस्ति? गेहः नाम गृहम्, अर्थात् गृहे कः अस्ति, परन्तु एतत् सूत्रमस्ति सद्यः तु। गेः कः इत्यत्र गेः इति सप्तमी विभक्तेः एकवचनान्तं भवति। कः इति तु प्रथमान्तं भवति, प्रथमा विभक्तेः एकवचनान्तं भवति। विभाषाग्रहः इत्यतः ग्रहः इति अनुवर्तते। धातोः परस्य परश्च धातोः परश्च धातोः प्रत्ययः परश्च एते अधिकाराः अत्र सम्बध्यन्ते। सूत्रस्य अर्थो भवति गेः कर्तरि नाम कर्ता यदा गेहः भवति, हम्म, गेहः नाम गृहं, गृहं किल? एव अस्तु। यदा कर्ता भवति। ग्रहः कः स्यात् नाम ग्रहेः कः, अत्र लेखनदोषः ग्रहेः इका निर्देशः धातोः कृतः अस्ति। नाम ग्रह इति धातोः कप् प्रत्ययः स्यात् नाम कप् प्रत्ययो भवति इति। हम्म। तथा उच्यते गृह्णाति धान्यादिकम्
इति गृहम् इति। नाम धान्यादीनां ग्रहणं करोति, अतः तत् गृहं भवति। सम्यक्। ग्रह नाम लक्षणया एष प्रयोगः अस्ति। वस्तुतः गृहं न गृह्णाति। गृहं तु एकं जडवस्तु अस्ति। पृथ्वी एकं जडवस्तु अस्ति। पृथिव्याः गतिः अस्ति चेत् सूर्यस्य आकर्षणशक्तिकारणात्। सूर्यः अपि जडपदार्थः एव। सूर्यस्य गतिरस्ति चेत् ईश्वरीय परमचेतनाकारणात्। अन्ततः मूले तु ईश्वरीय परमचेतना एव कारणं भवति। लक्षणया इदम् उच्यते। नाम तत्र वयं धान्यादिकं कुत्र स्थापयामः? गृहे स्थापयामः, स्वयं च गृहे भवामः। अस्माकं जीवनस्य सर्वोऽपि कालः प्रायशः 99% गृहे एव गच्छति। स्वकीयगृहे वा अन्यस्मिन् गृहे वा। अन्यस्मिन् गृहे नाम गृहात् कार्यालयं गताः चेत् कार्यालयः अपि एकप्रकारेण गृहमेव अस्ति खलु। अतः तर्हि ग्रहधातोः कप् प्रत्ययः भवति। कप् प्रत्ययस्य आ अवशिष्यते, ककारस्य इति संज्ञा भवति। ततः एकं सूत्रमस्ति, ग्रहिज्या वै व्यधि वष्टि विजति वृश्चति पृच्छति वृज्यतीनाम् इति च। अनेन सूत्रेण ग्रहधातौ विद्यमानस्य रेफस्य स्थाने ऋ इति सम्प्रसारणं भवति। ऋ आ हृ आ इति स्थितिः जायते। ततः सम्प्रसारणाच्च पूर्वरूपं भवति। गृह आ गृह विभक्तिकार्ये कृते सुप्रत्ययः तस्य अम् आदेशः गृहम् इति रूपं च सिद्धं भवति। इति अस्ति। अग्रे कथयति तात्। महोदय, आमां क्षम्यतां। ग्रहधातु इत्यस्य आदेशः किं भवति? ग्रहिज्या वै वशि आमाम् आं अत्र क्षम्यतां, गृह भवति वा? ग्रह इति धातुः अस्ति, हा कप् प्रत्ययः कृतः। इदानीं रेफः यः अस्ति, इज्ञणः सम्प्रसारणं भवति खलु। हा सत्यं, सम्प्रसारणं। ग्रहधातौ यणकः अस्ति। कित् प्रत्ययपरे? हा सत्यं। ग्रह, हा सत्यं। ग्रहधातौ यणकः अस्ति। हा ऋकारः अस्ति किल? न, ग्रहधातु रेपः। रेफः यण अस्ति। रेपः यण् अस्ति किल? यणः इक् सम्प्रसारणं भवति। अतः ओ तत् अस्तु, विपरीतरीत्या भवति किल? इको यणचि इत्यस्य विपरीतम्। हा सत्यं। अतः रेफस्य यथासङ्ख्यं ऋवर्णः सम्प्रसारणत्वेन आयाति। सत्यं सत्यं। ततः सम्प्रसारणाच्च इत्यनेन पूर्वरूपं भवति। ऋ अ इत्यनयोः स्थाने ऋ एव भवति। अनयोः ऋ अ अनयोः पूर्वम् अस्ति ऋवर्णः, अतः ऋ एव भवति। अतः गृ, क्षन्तव्य अत्र ह अपि लेखनीयम्। परन्तु एकस्य सूत्रस्य कृते एवं एकस्य धातोः कृते एतत् सूत्रं कृतं वा? क प्रत्यय अन्यत्रापि भवितुम् अर्हति किल? भवति भवति, परन्तु तत्र अन्यापि व्यवस्था अपेक्षिता भवति। तद् उत्तरोत्तरं ज्ञास्यते। यथा गेः कः अग्रे अस्ति, अस्तु अस्तु। शिल्पिनी शुन्, अग्रे भिन्नभिन्न अर्थे भिन्नभिन्नधातुभ्यः तत्र अनुवृत्त्यानुरोधेन एवं पठनीयं भवति। अस्तु महोदय। तर्हि एवं गृह अ मेलनेन गृह विभक्तिकार्यं कुर्मश्चेत् गृहम् इति रूपं सिद्धं भवति। इत्येवं रीत्या गृहम् इत्यस्य रूपस्य अत्र सिद्धिः जायते। एतावान् विषयः यदि अवगतः तर्हि अत्र अग्रिमः विचारः अस्माभिः द्रष्टुं शक्यते मान्यः। क्षम्यतां महोदय, तत् ग्रहीज्या व्ययि व्यथितु नीति परे करोति,
परन्तु तत्र च तु च नीति किति तत्र नीति च ग्रहणेन हा गतसूत्रं ओ इतः च इति अस्ति किल अस्तु अस्तु नीति इतः च अपि अनुवर्तनं भवति यथा एवमेवम् अस्तु अवगतम् अवगतम् ग्रहीज्या वैगृह्य अस्ति अत्र गतसूत्रमेव अस्ति वचिष्वपि यजादीनां किति च ग्रहणेन सत्यं अत्र कित् अपि अनुवर्तते अस्तु अस्तु अत एव तत्र उच्यते इति नीति च सम्प्रसारः तर्हि इति गृहं नीति हम्म। गृहम् एतस्य रूपसिद्धिः अवगता खलु आम् आम् अवगतम् अवगतं महोदय इदानीम् अग्रे कश्चन विशेषः उच्यते तात् स्यात् गृहाः दाराः इत्यत्र अस्ति विचारः नाम तस्मिन् तिष्ठति इति तत्स्थः तत्स्थस्य भावः तात् तात् स्यात् इति तात् स्थात् इति कथं वदति एकक्षणम् इदं पश्यामि हा अत्र लेखनदोषः अस्ति मन्ये तात् स्थात् इति न भवति तात् स्यात् इति भवति तत् पश्यन्तु अहं सम्यक् पाठं दर्शयामि किमस्ति गेः कः अत्र पश्यन्तु एतेन कदाचित् अत्र कदाचित् सम्यक् स्यात् अत्र सम्यक् अस्ति पश्यन्तु तात् स्यात् गृहदाराः तदेव यदा व्युत्पत्तिरालोचिता तदा गृहीता तत् लेखनदोषः गृहीतः तात् स्थात् इति न तात् स्यात् ओ, कथमस्ति यकारः आ, विस्मृतः आ, प्रायः अस्तु अस्तु महोदय अत्र वदामि तस्मिन् तिष्ठति इति तत्स्थः यथा गृहे तिष्ठति इति गृहस्थः तद्वत् तत्स्थस्य भावः तात्स्थ्यं श्यं प्रत्ययः भवति भावार्थे तत्स्थशब्दात् तत्स्थस्य पुनः वदामि तत्स्थस्य भावः तात्स्थ्यं तस्मात् तात्स्थ्यात् नाम तात्स्थ्य कारणात् हेतौ पञ्चमी अस्ति एषा नाम तस्मिन् तिष्ठन्ति काः तस्मिन् एकक्षणं महोदय मुख्या दूरवाणी आगच्छति हा वदतु महोदय कक्षा चलति कर्म अस्ति प्रथमवर्षे पठति अत्र हा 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 सः दास्यति टीएम्सी भवति अस्तु महोदय सङ्कलयिष्यामि धन्योऽस्मि धन्योऽस्मि अस्तु महोदय धन्योऽस्मि अस्तु सः वराकः द्वित्रिवारं कृतवान् अहं न उन्नीतवान् परन्तु अर्जेण्ट् स्यात् इति कृत्वा अधुना उन्नीतवान् दूरवाणीं क्षम्यतां चिन्ता मास्तु महोदय अग्रे आयान्तु हा तर्हि तस्मिन् तिष्ठन्ति अथवा तिष्ठति परन्तु अत्र बहुवचने अस्ति दाराः दाराः गृहे तिष्ठन्ति दारशब्दः नित्यबहुवचनान्तः पुल्लिङ्गे परन्तु बोधः जायते पत्न्याः भवती मम दाराः एवं न उच्यते भवत् नाम बहुवचने अस्ति इति नाम श्रीरामः सीतां वक्तुं शक्नोति भवती दाराः भवत्यः दाराः भवन्तु अथवा वाक्यप्रयोगम् एवं कर्तुं शक्नुमः सीता श्रीरामचन्द्रस्य दाराः सीता इति एकवचने एव परन्तु दारशब्दः बहुवचने एव प्रयुज्यते यदि बहवः तर्हि तत्र बहवः पत्न्याः सन्ति किल तत्र किं वदामः यदि कस्यचित् वस्तुतः आदर्शरूपेण कर्तुं शक्नोति वा? आदरस्तु सर्वदा करणीयः एव अन्यथा दुर्गतिः भवेत् अस्तु परन्तु अत्र किम् अस्ति यदि वस्तुतः कस्यचित् बह्व्यः दाराः सन्ति यथा दशरथः तस्य तिस्रः आसन् तर्हि सः किं वदति तर्हि न न सः दारः इत्येव वदिष्यति दारः इत्येव वदिष्यति परन्तु हा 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 कोपभवने मम दाराः कैकेयी
रोदनं करोति। अथवा कोपभवने केकेयी मम दाराः। तत्र हाँ कैकेयी इति अस्ति एकवचने, परन्तु दारशब्दः बहुवचने एव। यस्य एका अपि अस्ति पत्नी, तेन पत्नी यदि वक्तव्या, नाम एषा मम पत्नी अस्ति इत्यर्थे यदि दारशब्दः प्रयोक्तव्यः, तर्हि सः दारशब्दः बहुवचने एव भवति, एकवचनं द्विवचनं च न भवति। तर्हि तत्र अपि दाराः अस्ति दाराः सन्ति इति वदति प्रायः। दारः अस्ति इति न सम्भवति। न दा- दाराः अस्ति इति उक्तत्वात् एका एव पत्नी अस्ति इति वदति किल। तदापि दाराः इति बहुवचने एव प्रयोक्तव्यम्। हा हा तत्र क्रियापदं योजयामः तत्रैव भेदः भवति। नो चेत् आम् तत्र मम दाराः इति वदामः चेत् एका अस्ति वा बहवः बहुभिः न किं वदामि बह्व्यः सन्ति वा इति तत्र प्रश्नः जायते। आम्, आम्। अपि च पश्यन्तु, वैचित्र्यं पुल्लिङ्गे अस्ति शब्दः एषः। एवं किमर्थं महोदय पुल्लिङ्गे किमर्थं कृतवन्तः। यथा यथा हा भवत्याः काचित् महिला मित्रं, अस्तु। तर्हि अस्ति तु सा स्त्री, परन्तु शब्दः नपुंसकलिङ्गे अस्ति। हा मित्रं तु अस्तु मित्रं तु तत्र लिङ्गभेदः नास्ति इति वक्तुं शक्नुमः परन्तु तद्वदेव दाराः तु पत्नी एव तद्वदेव सर्वदा अस्ति किल। तद्वदेव हा तद्वदेव दारशब्दः। इदानीं यथा मित्रशब्द नपुंसकलिङ्गे विद्यमानेन मित्रशब्देन स्त्रियः अपि बोधः कार्यते, हा, सत्यं पुरुषस्यापि बोधो भवति, पुरुषस्य मि कृते अपि मित्रशब्दप्रयोगो भवति हा नपुंसक। हा यदि मित्रम् इति मम फ्रेण्ड् इति वदामः तत्र पुल्लिङ्गे अपि भवितुम् अर्हति तत्र तु सम्यक् अस्ति इति भाति। यदि मम न न, तत्रापि सम्यक् नास्ति तत्र। यथा किमर्थं यथा हा भवत्या दारशब्दविषये शङ्क्यते, तथा यदि दृष्टिः, तदा हम्म। तथा चेत् तत्रापि सम्यक् नास्ति, तथा चेत् किमर्थं तदेव वदामि, मम फ्रेण्ड् इति वदामि तर्हि तदेव तत्र वदामि, पुरुषः अपि भवितुम् अर्हति स्त्री अपि भवितुम् तदेव अर्हति किल। वदामि, तदेव वदामि। यथा भवत्या दारशब्दविषये शङ्क्यते, तद्वत् तत्र अहं वदामि, किं वदामि? पुरुषः चेत् मित्रः इति भवेत्, स्त्री चेत् मित्रा अथवा मित्री इति भवेत्। नपुंसकश्चेत् नपुंसकं चेदेव मित्रं भवेत्। किमर्थं नपुंसकलिङ्गता सर्वत्र इति चेत् तत्र किमुच्यते? सः संस्कृतभाषायां मित्रशब्दस्य कस्मिंश्चित् अर्थविशेषे मित्रशब्दस्य कश्चन विशिष्टः लिङ्गधर्मः अस्ति। लिङ्गधर्मः नाम सः शब्दः सुहृदर्थे नपुंसकलिङ्गे एव भवति। हम्म, सत्यम् एवमेव संस्कृतवाङ्मये दारशब्दः सर्वदा पुल्लिङ्गे एव भवति, किञ्च सर्वदा नित्यबहुवचनान्त एव एष शब्दः सत्यं सत्यम् इति अत्र विवेकः करणीयः। प्रायः गृहे पुल्लिङ्गवत् कार्यं करोति इति कारणेन गृहे पुरुषः एव कार्यं करोति महिलाः इतोपि इतोपि अत्र किञ्चित् वक्तुं शक्यते। गृहे दारासिंहाः भवन्ति, अतः एतद् मा वदतु महोदय। अस्तु अस्तु न, यथा दारासिंहः सर्वान् उत्थाय उत्थाय अधः, नाम तस्मात् सर्वेपि भीतिं प्राप्नुवन्ति। अरे दारासिंहस्य नाम श्रुतमस्ति स्यात् किल? आम् आम् महान् प्रसिद्धः, पञ्जाब राज्यस्य महान् प्रसिद्धः। दारासिंहः सत्यं यथा सत्यं वर्तमाने आसीत् खलु ग्रेट् खली। हा हा सत्यं ग्रेट् खली कुत्र ते जानन्ति वा? तत्र नार्त् इण्डिया मध्ये अस्ति तत् जानामि। हिमाचलप्रदेशीयः अस्ति सः। एवं वा अस्तु मम सोलनजनपदादेव अस्ति सः। सोलनजनपदस्य सिरमौरजनपदस्य च बार्डर् मध्ये तस्य गृहं भवति। अतः तद्वत् दारासिंहः, अतः गृहे दारासिंहः जायन्ते एताः कदाचित्। अस्तु अस्तु तत्तु हासाय उच्यते, परन्तु दारशब्दः अत्रापि अस्ति, व्युत्पत्तिरस्ति, तत् कदाचित् यदा अस्य शब्दस्य आगमिष्यति तदा द्रक्ष्यामः। अस्तु, अस्तु महोदय तर्हि तात्स्थ्यात् नाम गृहे तिष्ठन्ति, वस्तुतः गृहे दाराः एव खलु तिष्ठन्ति। पुरुषाः तु अधिकतया अर्जनाय बहिः गच्छन्ति। यद्यपि दाराभिः गृहे स्थातुं न शक्यते नाम बहिः गन्तुं न शक्यते इति नास्ति, परन्तु तासाम् अथवा तेषां दाराणां
जीवनस्य कश्चन कालः भवति, तत्र अन्यः विकल्पः न भवति, तदा ताभिः पत्नीभिः अथवा दाराभिः गृहे एव स्थातव्यं भवति। यथा अपत्योत्पत्तेः परं 5 वर्षाणि एकस्मै अपत्याय देयानि एव। तत्रापि द्वित्राणि यदि अपत्यानि जातानि तर्हि तु समग्रं जीवनमेव गृहे एव स्वाहा। अतः सः एकः अपरिहार्यः विषयः भवति, ताः गृहे एव तिष्ठन्ति इति कारणतः तात्स्थ्यात् नाम गृहे तिष्ठन्ति इति कारणतः लक्षणया दाराः अपि गृहाः भवन्ति। अतएव गृहिणी गृहमुच्यते इति अपि भवद्भिः श्रुतं स्यात्। न गृहं गृहमित्याहुः, नाम गृहं गृहं न भवति, किन्तु गृहिणी गृहमुच्यते। गृहं किं भवति? गृहं वस्तुतः गृहिणी भवति। यत्र गृहिणी भवति तद् गृहं भवति वस्तुतः। यत्र गृहिणी न भवति तत्र गृहं न भवति, तत्तु सः तु सन्न्यासिनाम् आश्रमः भवति। अतः गृहशब्दः पत्न्यर्थे अपि प्रयुक्तः अस्ति इत्यस्ति अत्र विशेषः। लक्षणया इदं साध्यते, आम् तदेव आम् अत्र सत्यं वदन्नस्ति सत्यं। व्याख्याकारः। पश्यन्तु। गृहे तिष्ठति गृहिणी इति वदति वा? किम् अस्ति महोदय? आमां, गृहे तिष्ठति इति गृहिणी। इन् इन् न न इन् गृहिणी एव गृहम् इति। परन्तु गृहिणी शब्दः अपि इन् प्रत्यय तत्तु भिन्न भिन्न प्रकारेण न, गृहम् अस्याः अस्ति इति गृहिणी अत्र। तत् हा हा अस्तु, अस्य अस्मिन् अस्ति इति वा? तत् गुणी शब्दवत् भवति वा? दण्डी, दण्डः अस्य अस्ति इति दण्डी। दण्डी, हा सूत्रं किमस्ति? तस्य अथ अस्मिन् इनिठनौ अथ इनिटनो वा? अस्तु अस्तु। दण्डी आयुधी तस्य अस्य अस्मिन् अर्थी। अस्ति इति किमपि अन्यत् सूत्रमपि अस्ति न? तत्र ओ, तत्तु मतु प्रत्ययः अस्ति, क्षम्यताम्। अस्तु अस्तु। तस्य सविधेव अस्ति इदमपि अतिनीठनम्। अत्र पश्यन्तु, मतुपः अर्थः तदस्यास्त्यस्मिन् इति मतु। हा, तदस्य अस्मिन् इति मतु। अस्मिन् इति मतुः अत्रैव अग्रे अस्ति। अत इनिठनौ कहाँ गए? ये तो बेइज्जती हो गई हमारी। अस्तु अस्तु, वदामि वदामि। एतद् अस्तु। 5294 हा हा, दूरे न स्यात्। अत इनिठनौ अत्र 52,114 मध्ये अस्ति, दूरे अस्ति। परन्तु हा, तदेव अनुवृत्तिः ओ, अस्ति। अनुवृत्तिः अस्ति। अस्तु अस्तु। तस्यास्तस्मिन् इति मतुः। अत बेज्जति न जातं, सम्यक्। अस्तु, तर्हि सविधा नास्ति, तत्र अग्रे अस्ति, परन्तु मतुपधिकारः महान् अस्ति। तत् बहूनि सूत्राणि सन्ति एतानि। अत्र सर्वत्रापि मतुबर्थः अस्ति, पश्यन्तु। एवं वा? अस्तु। अपि बहु दूरे अपि नास्ति, 94। एषः तु 15। 115 अस्ति। अत्र मतुबर्थस्य अनुवृत्तिः भवति। हा, प्रथमा अस्तु महोदय। सम्यक्, तर्हि एष विषयः स्पष्टः। अस्तु महोदय। तर्हि अद्य भवती स्वपतिमहोदयस्य कृते वक्तुं शक्नोति गृहे, अहं गृहमस्मि, अहं गृहः अस्मि, मया नूतनः प्रयोगः पठितः। किं चेष्टः वक्तव्यं, किं वक्तव्यं महोदय? न, भवती स्वपतिमहोदयाय गृहे वक्तुं शक्नोति, अहं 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 गृहमस्मि वा? वंशीसुधा गृहमस्ति इति। ओ, तत् लक्ष्मणन् महोदय अपि स्वभार्यायै वक्तुं शक्नोति, भवती गृहमस्ति। तर्हि तत्र तु द्रव्यं भवति वा इति अस्तु अस्तु, चिन्ता मास्तु। अस्तु, एकं सूत्रं वदामि महोदय। अद्य तु अस्तु, वदन्तु। तत् श्रुतवती, परन्तु किञ्चित् क्लेशः इति पुनः श्रोतव्यमस्ति। किं सूत्रमुच्यते? तत्र तव्यतव्यतनीयरः इति अस्ति किल? तयोरेव कृत्यक्तकलत्राः इति तु उक्तवती प्रायः। तव्यतव्या अनीयरः इति सूत्रमस्ति तृतीय अध्याये प्रथमपादे। सूत्रसङ्ख्या अपि कुत्र कुत्र अस्ति इति ज्ञातव्यमस्ति महोदय, नो चेत् तत्र भ्रमः जायते। पश्यतु, तयोरेव कृत्यक्तकलत्राः तु तृतीय अध्याये चतुर्थपादे अस्ति। एतत् सूत्रं तृतीय अध्याये प्रथमपादे कृत्याः इत्यस्मात् पूर्वसूत्रमस्ति एतत् सूत्रं। तव्य अनीयरः तस्मादेव अस्ति। नार्हति खलु? ओ नो, क्षम्यतां, तस्मात् 95-96 अस्ति। अस्तु अस्तु, तत्र
व्याख्याने प्रथमवाक्यं किमस्ति धातोरेते प्रत्ययाः स्युः इति उक्तं धातोः अधिकारे एव एते प्रत्ययाः भवति तव्यत् तव्य अनियरः अनियर् इति प्रत्ययत्रयं धातोरेव भवति इति प्रथमवाक्यम् उच्यते तकार यदि मम अवश्यं वदन् परिष्कारं करोतु। परिष्कारं कुर्वन्तु महोदय तकार तकाररेफौ स्वरार्थौ अस्तु तकाररेफौ स्वरार्थौ इति उक्तम् इत्युक्ते तत्र तव्यत् इत्यस्मिन् यः तकारः इत्संज्ञः अस्ति अपि च अनीयर् इत्यस्मिन् यः रेफः इत्संज्ञकः वर्णः अस्ति ते द्वे वर्णे इत् स्वरार्थं स्वरप्रक्रियाम् उद्देश्य कार्यं कुर्वन्ति यत् तकारः अस्ति तत्तु तित् भवति तव्यत् इति यथा तकारः इत्संज्ञा भवति तस्मात् तत् तित् भवति तकारः तित् न भवति तव्यत् तित् भवति हा त इत ओ यस्य अस्तु अस्तु तव्यत् किं वदति महोदय पुनः वदति महोदय तकारः तित् न भवति तकारः तु इत् भवति अस्तु तित् यः अस्ति सः तव्यत् अस्ति प्रत्ययः अस्ति यतः त इत यस्य सः तित् बहुव्रीहिः अस्ति तत्र हा अतः यत् अन्यपदार्थः तव्यत् भवति तव्यत् तित् भवति इति कारणात् तित् स्वरितम् इति सूत्रेण स्वरितस्वरः भवति इति तत्र सूत्रे उक्तमस्ति अनियर् इत्यस्मिन् यदि रेफः इत्संज्ञा भवति तत्तु रित् भवति रेफः रित् न अनियर् रित् भवति इति कारणात् तत्र उपोत्तमं रिति इति सूत्रेण तत्र अपि स्वरविधानं भवति इति सूत्रे उक्तमस्ति अतः तत्र तकारः रेपः एते द्वे वर्णे स्वर द्वौ वर्णौ क्षम्यतां द्वौ वर्णौ स्वरविधानार्थं स्तः इति वदति तस्मात् अनन्तरम् एदितव्यम् इति अस्ति एदितव्यम् इति एध् धातुतः तत्र तव्यानियर् इति सूत्रेण भावार्थे तव्यत् प्रत्ययविधानं भवति एध धातुतः तव्यत् यदि भवति तस्मात् अनन्तरम् इडागमः भवति यतोहि आर्धधातुकस्य ड्वलादेः इति सूत्रेण वल् प्रत्याहारस्थवर्णः अस्ति तकारः प्रत्ययस्य इडागमः भवति इति कारणात् तत्र तकारः वल् प्रत्याहारस्थवर्णः अस्ति अतः प्रत्ययस्य इडागमः भवति अतः एद् इ तव्यत् क्षम्यतां तव्यत् इति भवति अतः एदि तव्य इति भवति सुविधानं तत्सर्वं भवति कृत्तद्धितसमासः चेत् प्रातिपदिकसंज्ञा भवति तस्मात् अनन्तरं सुविधानं भूत्वा तत्र एदितव्यम् इति भवति इति कृदन्तं भवति इति कारणात् तत्र एदितव्यम् इति रूपं भवति एदितव्यं भावार्थे अस्ति इति कारणात् कर्तुः क्रिया एव बोधयति किमर्थमस्ति एतत् भावार्थ तयोरेव प्रत्यक्तकलत्राः इति सूत्रेण तत्र तयोरेव नाम तयोः इत्युक्ते तत्र भावे कर्मणि एव भवति एते प्रत्ययाः तत्र तु तर्हि अत्र कर्मणि किमर्थं न जातं भावे एव किमर्थं जातः प्रत्ययः तव्यत् तत्र तु कर्मणि अपि भवति न तत्र कथं भवति एकनिमिषः महोदय क्षम्यताम् तत्र अनेन सूत्रेण तु भावार्थे एव विहितः अस्ति न तव्य अनियर् इति सूत्रेण तु भावार्थे विहितः तत्सत्यम् अहं पृच्छामि एदितव्यम् इत्यत्र तव्यप्रत्ययः सत्यं भावे जातः कर्मणि किमर्थं न जातः कर्मणि किमर्थं न जातः इत्युक्ते कर्मणि प्रत्ययः यदि भवेत् तर्हि धातुः कीदृशः अपेक्षितः सकर्मकः धातुः अस्तु ओके एष अस्तु धातुः कीदृशः अस्ति एत् धातु अकर्मकः अस्ति अतः सत्यं कस्मिन् अर्थे एव प्रत्ययः भविष्यति भावार्थे एव भवति अस्तु इति तत् अहं उत्तमम्
उत्तमम्। एधनीयम् इत्यत्रापि तथैव भावे औत्सर्गिकम् इत्यतः भवति अग्रिमे पाठे वदिष्यति वा? किं हा हा, अस्तु महोदय। किम् एधनीयमिति वदामि वा? हा, तदेकम् उच्यताम्। हा, तत् उक्त्वा तत्र हा, अपि च एदितव्यम् इति किं तत्र तु भावार्थे अस्ति इति कारणात् तत्र कर्तुः कीदृशः अपि भवेत्, एकवचने भवेत्, बहुवचने भवेत्, तत्र रूपपरिवर्तनं न भवति। तेन एदितव्यं, ताभ्याम् एदितव्यं, तैः एदितव्यम् इति किमपि भवेत्, तत्र भेदः न भवति। आम्। भावार्थे अस्ति। एधनीयम् इति तु तत्रापि तव्य अनियर् इति प्रत्ययेन तत्र अनियर् प्रत्ययस्य विधानं भवति। रेपः इत्संज्ञा भूत्वा एधयोगः अनीय इति भवति। तत्र इडागमः न भवति, यतोहि अकारः वल् प्रत्याहारस्थवर्णः नास्ति इति कारणात् तत्र एधयोगः अनीय, एधनीय इति एव रूपं, सुप्रत्ययविधानम् अनन्तरम् एधनीयम् इति रूपं भवति महोदय। समीचीनं, बहु उत्तमं, महान् सन्तोषः। अस्तु, अग्रे तत्र अग्रिमकक्षायां वदामि महोदय। इतः अग्रे अग्रिमकक्षायां शक्यते खलु? आम् आं वदामि। तत्र अग्रिमकक्षायां सम्पूर्णम् उक्त्वा तत्र समापयिष्यामि। अस्तु अस्तु, अस्तु, उत्तमम् उत्तमम्। अस्तु। अद्यतनपाठम् आदाय केऽपि प्रश्नाः यदि स्युः वदन्तु, अन्यथा मङ्गलाचरणं कुर्मः। नास्ति महोदय। अस्तु मान्यः। या। ॐ विश्वानि देव सवितर्तुरितानि परासु वा यद्भद्रं तन्न आसु वा। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रार्हन्ति जनैरोन्यैर्महर्षिप्रतिमं तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराम्। पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकाध्यायन पतञ्जलिभ्यः श्रुतिविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। एवञ्च मान्यः, अस्माकं क्रमे वैयाकरणसिद्धान्तकौमुद्याः पूर्वकृतप्रकरणस्य अस्य एषः 19. पाठः सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमविषयमादाय उपस्थिताः भविष्यामः। नमामः। शुभदिनम्। धन्यवादः महोदय। शुभदिनम्।